सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। रामरावणयोः युद्धस्य अनन्तरं कदाचित् सभा प्रवृत्ता। तदवसरे युद्धविषये लङ्कादिविषये च चर्चा प्रवृत्ता। अशोकवने स्थितानां पुष्पाणां वर्णाः अनेकविधाः आसन् ननु इति। नैव, तत्र सर्वाणि अपि पुष्पाणि श्वेतवर्णानि आसन् इति अवदत् सीता। श्वेतपुष्पाणि क्व? सर्वाणि रक्तवर्णानि ननु आसन् इति अवदत् आञ्जनेयः। रक्तवर्णीयं पुष्पम् एकमपि न आसीत् तत्र, सर्वाणि आसन् श्वेतानि एव इति अवदत् सीता। आर्ये, तत्र श्वेतवर्णीयं क्व आसीत्? सर्वाणि अपि रक्तवर्णीयानि एव आसन्, आञ्जनेयः अवदत्। एतत् श्रुत्वा सभास्थः कश्चन अपृच्छत्, एतौ उभौ अपि परस्परविरुद्धम् अभिप्रायं वदतः, कस्य कथनं वास्तविकम् इति। तदा श्रीरामः हसन् अवदत्, उभयोः अपि कथनं युक्तम् एव अस्ति। तत् कथं सम्भवेत्? एकः यत्र सर्वाणि रक्तपुष्पाणि पश्येत्, तत्रैव अपरः श्वेतपुष्पाणि द्रष्टुं कथम् अर्हेत्? अपरः अपृच्छत्। तदा रामः पुनः अवदत्, तत् असम्भवं न। तत्तस्य दृष्टिम् अवलम्ब्य तादृशी भावना भवति। यस्मिन् क्षणे यस्य यादृशी दृष्टिः, तादृशी भावना तेन प्राप्यते। अशोकवने स्थिता अपि सीता सर्वदा शान्ता भवति स्म। अतः एव सा सर्वत्र श्वेतवर्णतां पश्यति स्म। आञ्जनेयेन किमर्थं सर्वत्र रक्तवर्णता दृष्टा? रावणस्य विषये, स्वस्य असहायकतायाः विषये, रावणेन कृतस्य कार्यस्य विषये, राक्षसानां विषये च तस्य महान् क्रोधः भवति स्म। अतः सः सर्वत्र रक्तवर्णताम् अनुभवति स्म। एवं तर्हि किं तत्र विविधवर्णीयानि पुष्पाणि आसन्? आम्, उद्याने विविधवर्णीयानि पुष्पाणि भवन्ति एव सहजतया, किन्तु सीता आञ्जनेयः च अन्तरङ्गे प्रबलं भावं वहतः स्म इत्यतः तौ श्वेतवर्णतां रक्तवर्णतां च दृष्टवन्तौ इति अवदत् रामः।